देव्य परादक्षमापन स्तोत्रम। गुरु आद्य शंकराचार्य। ना मंत्रं नो यंत्रं तदपि च न जाने स्तुतिमहो न चावानं ध्यानं तदपि च न जाने स्तुति कथा न जाने मुद्रास्ते तदपि च न जाने विलपनं परं जाने मातस् तदनुसरणं क्लेशहरणम् विधेरज्ञानेन द्रविणविरहेण लसतया विधेया शक्या त्वा तव चरणयोर्याच्युतरभूत् तदेतच्छन्तव्यं जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत कोचदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननी बहवा शान्ति सरला परं तेषां मध्ये विरलतरलोहं तव सुता मदीयोऽयं त्यागा समुचितमिदं नो तव शिवे कुपुत्रो जायेत कोचदपि कुमाता न भवति जगन्मातर्मातस्तव चरणसेवा न रचिता न वा दत्तां देवी द्रविणमपि भूयस्तव मया तथापि त्वं स्नेहं मयि निरुपमं यात् प्रकुरुषे कुपुत्रो जायेत कोचदपि कुमाता न भवति परित्यक्ता देवा विविधविधसेवा कुलतया मया पञ्चाशीते रधिकमपनीते तु वयसि इदानीं चेन्मातास्तव यदि कृपा नापि भविता निरालम्बो दरजननिकं यामि शरणं स्वपाको जल्पाको भवति मधुपाको पमगिरा निरातङ्को रङ्को विहरति चिरङ्कोटकनकै तवापर्णे कर्णे विशति मनुभर्णे फलमिदं जनाको जानीते जननी जपनीयं जपविधौ
चिताभस्मालेपो गरलमशनं दिक्पटधरो जटाधारी कंठे भुजगपतिहारी पशुपति कपालीभूतेशो भजति जगदीशो कपदिवीं भवानीं त्वत्पाणि ग्रहणपरिपाटी फलमिदं न मोक्षास्याकाङ्क्षा भवविभनवाञ्छा च न मे न विज्ञानापेक्षा शशिमुखी स्वेच्छा न पुनः अतस्त्वं संयाचे जननी जननं यातु मम वै मृडानि रुद्राणि शिव शिव भवानी तिजपिता नाराधितासि विधिना विविधोपचारै किं रोचन चिंतन परैर्न कृतं वचोभिः श्यामे त्वमेव यदि किंचन मय्यनाथे दक्षे कृपामुचितमम्ब परं तवैव आपसुमगनं सुमरणं त्वदीयं करोमि दुर्गे करुणारवेशी नेतच्छटत्वं मम भावयेथा क्षुधातृषार्ता जननीं सुम्रन्तीम् जगदम्ब विचित्र किं परिपूर्णास्ति चेन्मयी अपराध परंपरा नहि माता समुपेक्षते सुतं मत्समापातकी नास्ति पापग्नि तु समानहि एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु। ओम देव्य प्रादक्षमापन स्तोत्रम नमो नमः।